सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्ताय प्रसन्नवरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय कररूपाय ते नमः। विश्वरूप स्वरूपाय नमस्ते ब्रह्मचारिणे भक्तप्रियाय देवाय नमस्तुभ्यं विनायकं। त्वां विघ्नशत्रुदलनेति च सुन्दरेति भक्तप्रियेति सुखदेति फलप्रदेति विद्याप्रदेति अघारेति ते तेभ्यो गणेशो नित्यमेव। त्वं वैष्णवी शक्ति अनन्तवीर्या विश्वस्य बीजं गणेश पूजने कर्म न्यूनम् अधिकं कृतं तेन सर्वे सर्वात्मा प्रसन्नो सुसदाम अनया पूजा गणेशां प्रियन्तां मम। ऐसा कहा हे भगवान की संभाल मंगलाय सुभाषस्ताय साधनाय जलाधिनाथाय नमो नमस्ते। ब्रह्मा मुरारी त्रिपुरान्धकारी भानु शशि भूमिसुतो बुधश्च पुरुष शुक्र शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। देवभ्यो नमः। प्रार्थना नमस्कारं समर्पयामि। सूर्यमथेन्द्रुच्च पदवीं सन्मङ्गलं मङ्गल सद्बुद्धिं च बुधो गुरुश्च गुरुतां शुक्रं सुखं संसरे राहुर्बाहुबलं करोति सत्यं केतु कुलस्य उन्नतिं नित्यं प्रीतिकरां भवन्तु मम ते सर्वे अनुकूलाग्रहाः। अनया पूजा सूर्यं प्रियन्तां मम। मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगविरदानगम्यं वन्दे विष्णुभवभयहरणं सर्वलोकैकनाथम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यस्तवै वेदैः साङ्गपदक्रमोऽतिनिर्धैर्गायन्ति यं श्यामगा ध्यानावस्थुतद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणाः देवाय तस्मै नमः। श्रीकृष्णदेवाय तं तोयं यथा गच्छति सागरं सर्वं पापात्मा पापसंभवः त्राहि मां पुण्डरीकाख्य सर्वपापहरो। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ओम नमो ब्रह्मदेवाय गो ब्रह्मचाय जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। विप्रप्रसादात् धरणीधरोऽहं विप्रप्रसादात् कमलाभरोऽहं। आज जमन इज्जत होती है याद कर। नमस्कृत्यं पितामहं विष्णुरुद्रं श्रियं देवी वन्दे भक्त्यां सरस्वतीं। अस्थानाधिपं नमस्कृत्यं गृहनाथं निशाकरं धरणीगर्भसम्भूतं सस्पुत्रं बृहस्पतिं दैत्याचार्यं सदा। अब निम्नलिखित मन से सभी श्री पद्मनाभस्तु नैऋत्यां मधुसूदनः पश्चिमे पाद गोविंदु बायाभ्यां तु जनार्दन उत्तरे श्रीपतिं रक्षेत् ईशान्यां तु महेश्वर ऊर्ध्वं गोवर्धनो रक्षेत् अधो अन्तस्तथैव च एवं दश दिशो रक्षेत् वासु। स्वस्ति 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 बृहस्पति धातु। ओम स्वस्ति न इन्द्रो विनश्रवाः स्वस्ति नस्तार्क्ष्यो शत्रुः बृहस्पतिः नमः। भगवान एक बार हुआ हो फूल वाले है हर फूल वाले खाली सब। अरे चल कपूर धागे खा जा। गौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। गजनीगर्भसम्भूतं कर्पूरं सुदीप्तं आर्तिकमहं कुरु मे पश्चिमां वरदो पूजा मध्ये सर्वदेवाय देवताभ्यो नमः। देवताभ्यो शालिग्राम एतत् आतिथ्यं समर्पयामि। एक बार बोलो विष्णु भगवान की जय। तो देखा हमसे कथा सुनत एक बात जान, एक जान सारण्य ऋषि सौनकादय प्रपक्ष मुनय सर्वे सूतम पौराणिकम खलु ऋषि अवसरु बसे तपसा किम प्राप्त तत्व कथे स्व महामुनि सूतवाच नारदे नैव संपृष्टो भगवान् कमलापति सुरक्षित तथैवाह।